सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। उचितं न कृतं त्वया। बुन्देलखण्डस्य शासकः अनिरुद्धसिंहः महाशूरः। तस्य भगिनी सारन्धा। सा भ्रातरं सर्वदा शौर्यकार्ये प्रोत्साहयति स्म। अनिरुद्धशीतलादेव्योः विवाहः अचिरात् एव सम्पन्नः। किन्तु अन्तःपुरे स्थित्वा रसभरिताः रात्रीः यापयितुं नास्ति अवसरः अनिरुद्धस्य जीवने। स तु रणरङ्गे रात्रीः यापयति। नवोढा पत्नी पूजादिषु मग्ना सती देवं प्रार्थयते, मम पतिः अचिरात् एव ससुखम् आगच्छतु इति। नीरवा रात्रिः। सारन्धा शीतला च चिन्ताक्रान्ते स्तः। रणरङ्गं गतस्य अनिरुद्धस्य का गतिः इति न ज्ञायते इति। तावता कश्चन तरुणः प्रकोष्ठस्य द्वारम् अपवार्य अन्तः आगतः। तस्य शरीरं समग्रम् आर्द्रम् आसीत्। हस्ते खड्गादिकं न दृश्यते स्म। सः आसीत् अनिरुद्धः एव। आश्चर्यम् अनुभवन्ती सारन्धा अपृच्छत्, भ्रातः, किमर्थं क्लिन्नः असि? अनिरुद्धः अवदत्, नदीं तीर्त्वा आगतं मया। आयुधानि क्व गतानि? सारन्धा कोपमिश्रितेन स्वरेण अपृच्छत्। शत्रुभिः वशीकृतानि। क्षीणस्वरेण अवदत् अनिरुद्धः। सहकारिणां सैनिकानां का कथा? पुनः कठोरस्वरेण अपृच्छत् सारन्धा। सर्वे वीरस्वर्गं प्राप्तवन्तः। एतत् श्रुत्वा महान्तं विषादम् अनुभवन्ती सारन्धा अवदत्, त्वया कुलस्य गौरवं नाशितम्। अनुचितं कृतं त्वया। कुलघातकोऽसि। तव मुखदर्शनमपि पापाय। अनिरुद्धः क्षणकालं स्तब्धः। तस्य मुखात् एकमपि वचनं न निर्गतम्। क्षणानन्तरं सः, भगिनी, सुकाले मयि विवेकजागरणं कृतं त्वया। एषोऽहं त्वां प्रणमामि इति उक्त्वा ततः प्रस्थितवान् एव। आगतः पतिः प्रतिप्रस्थितः इत्यतः शीतलादेवी आर्द्रस्वरेण अवदत्, आर्यपुत्र, आर्यपुत्र। सारन्धा तस्याः हस्तं प्रेम्णा गृहीत्वा तां प्रकोष्ठस्य अन्तः अनयत्। अन्तःपुरात् निर्गतः अनिरुद्धः नदीतीरं गतवान्। तरन् नदीं तीर्त्वा अपरं तीरं प्राप्य सः अदृश्यः अभवत्। ततः मासत्रयम् अतीतं। कश्चन भटः धावन् सारन्धाम् अवदत्, महाराजः अनिरुद्धसिंहवर्यः विजयं प्राप्य आगच्छन्नस्ति इति। तस्य स्वागताय सज्जा अभवत् सारन्धा शीतलादेव्या सह। शीतलादेव्याः हस्तयोः स्वागतद्रव्याणि आसन्। तस्याः मुखे सन्तोषः विलसति स्म।